श्रीगुरुभ्यो नमः। गौण्यसम्भवात् यत्पुनरुक्तं प्रागुत्पत्तेस्तद्भावश्रवणात् गौणी प्राणानाम् उत्पत्तिश्रुतिरिति तत् प्रत्याह गौण्यसम्भवादिति। पूर्वसूत्रे प्राणानाम् उत्पत्तिरस्ति इति तावन्मात्रम् उक्तम्। परन्तु पूर्वपक्षे प्राणानाम् उत्पत्तिश्रुतिः गौणी अनुत्पत्तिश्रवणात् इति पूर्वम् उक्तमासीत्। अतः तत्र प्राणानाम् उत्पत्तिश्रुतिः गौणी न भवति इति प्रथमतः निरूपणीयम्। तदर्थम् इदं सूत्रं गौण्यसम्भवात् इति सूत्रम्। गौण्यसम्भवात् इत्यस्य विग्रहः कथम् इत्युक्ते गौण्याः असम्भवः गौण्यसम्भवः। इयम् उत्पत्तिश्रुतिः या वर्तते तस्याः गौणत्वासम्भवः सूत्रार्थः। गौणी उत्पत्तिः इति वक्तुं न शक्यते। कुतः? यदि गौणी उत्पत्तिः तदा प्राणानाम् अनादित्वं स्वीकार्यम्, उत्पत्तिः श्रुतिः गौणी चेत् उत्पत्तिर्नास्ति इति भविष्यति। तथा चेत् प्राणानाम् उत्पत्तिरेव नास्ति इति स्यात्। प्राणानाम् उत्पत्तिर्नास्ति चेत् अनादित्वात् तदेव सौम्येदमग्र आसीत् एकमेवाद्वितीयम् इति अद्वितीयत्वप्रतिज्ञा हानिः। एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा हानिश्च भवति। यतः प्राणानाम् अनादित्वे तत्कार्यत्वाभावात् कारणरूपसदात्मकत्वं नास्ति इति कृत्वा प्रतिज्ञा हानि स्यात्। तदुच्यते न हि प्राणानाम् उत्पत्तिश्रुतिः गौणी सम्भवति प्रतिज्ञाहानि प्रसंगात्। प्रतिज्ञाहानि प्रसंगादिति हेतोः पुनः विवरणं क्रियते भाष्यकारैः। तस्मिन्नु भगवो विज्ञाते सर्वमिदं विज्ञातं भवति इति हि एकविज्ञानेन सर्वविज्ञानं प्रतिज्ञाय तत्साधनाय इदमाम्नायते एतस्मात् जायते प्राणः इत्यादि। सा च प्रतिज्ञा प्राणादेः समस्तस्य जगतः ब्रह्म विकारत्वे सति प्रकृति व्यतिरेकेण विकाराभावात् सिद्ध्यति। गौण्यान्तु प्राणानाम् उत्पत्तिश्रुतौ प्रतिज्ञेयं हीयेत। तकोपनिषदि तस्मिन्नु भगवो विज्ञाते सर्वमिदं विज्ञातं भवति इति प्रश्नः। एकविज्ञानेन सर्वविज्ञानं कथं भवति प्रश्नः। प्रश्नस्य उत्तरावसरे सर्वं जगत् तस्मादेव उत्पन्नम् इति निरूप्यते। तस्मादेव उत्पन्नम् इत्युक्ते एकविज्ञानेन सर्वविज्ञानं कथं सिद्ध्यति इत्युक्ते यथा मृदसकाशात् घटः उत्पद्यते, मृदि तिष्ठति, लयकाले मृदि एव लयमेति। अतः स्थितिदशायाम् अपि घटः मृदः भिन्नो न भवति, मृदात्मकः एव भवति। एवञ्च कार्यं सर्वदा उपादानकारणात्मकं भवति इति लोके दृश्यते। तद्वदेव सर्वं जगत् ब्रह्मणः सकाशात् उत्पन्नं, ब्रह्मण्येव तिष्ठति, ब्रह्मणि लयमेति चेत् ब्रह्मोपादानकं सर्वं जगत्। तथा च सर्वं ब्रह्मतादात्म्यापन्नं ब्रह्मात्मकम् इति कृत्वा ब्रह्मज्ञानेन ज्ञातं स्यात्। इदानीं प्राणानाम् उत्पत्तिः ब्रह्मणः सकाशात् न जाता, प्राणानाम् उत्पत्तिरेव नास्ति इति उच्यते चेत् तर्हि प्राणाः पृथक् सन्ति इति कृत्वा सर्व अन्तर्गत प्राणानां ब्रह्मविज्ञानेन विज्ञानं नैव सम्भवति प्राणानां ब्रह्मात्मकत्वाभावात्। तथा च एकविज्ञानेन सर्वविज्ञानप्रतिज्ञायाः उपक्रान्तायाः हानि स्यात्। तस्मात् अत्र प्राणानाम् उत्पत्तिश्रुतिः गौणी न भवितुमर्हति। एतस्मात् जायते प्राणः मनः सर्वेन्द्रियाणि च खं वायुर्ज्योतिरापः पृथिवी इन्द्रियं मनः इत्यादौ तत्र सर्वमपि ब्रह्मणः सकाशात् जायते इति उक्तमस्ति। एवञ्च तत् मुख्यमेव जन्म, मुख्या एव उत्पत्तिः इति अवश्यं स्वीकार्यम्। तथा च प्रतिज्ञातार्थम् उपसंहरति। पुरुष एवेदं विश्वं कर्म तपो ब्रह्म परामृतम् इति। पुरुष एव इत्युक्ते
प्रक्रान्तं यत् भूतयोनिशब्देन प्रक्रान्तं वस्तु जगत्कारणं ब्रह्म तदेव इदं सर्वम् इति उपसंहारः। आरम्भे प्रतिज्ञा, मध्ये उपपादनम्, अन्ते ब्रह्मैवेदं सर्वम् इति उपसंहारः कृतः। एतच्च प्राणानां मुख्या उत्पत्तिश्रुतिर्भवति चेदेव युज्यते। ब्रह्मैवेदं विश्वम् इदं वरिष्ठम्। ब्रह्मैवेदं विश्वम्, विश्वं सर्वमपि ब्रह्मैव, वरिष्ठं ब्रह्मैव इदं सर्वम् इति अत्र उच्यते। तथा मुण्डकोपनिषदि यथा इयं प्रतिज्ञा अस्ति तथा बृहदारण्यकोपनिषदि बृहदारण्यकोपनिषदि अपि इयमेव प्रतिज्ञा एवमेव उपपादनं वर्तते। तथा आत्मनो वा अरे दर्शनेन श्रवणेन मत्या विज्ञानेन इदं सर्वं विदितम् इति। इत्येवं जातीयकासु श्रुतिषु एषैव प्रतिज्ञा योजयितव्या। एवमेव प्रतिज्ञायाः उपपादनं तथा च सर्वस्य ब्रह्मणः उत्पत्तिः इत्यादिकं तत्राप्यस्ति। अतः प्राणानाम् उत्पत्तिश्रुतिः गौणी न भवितुमर्हति। कथं पुनः प्रागुत्पत्तेः प्राणानां सद्भावश्रवणम्? यदि प्राणानामपि उत्पत्तिरस्ति तर्हि उत्पत्तेः प्रागेव प्राणानां सद्भावः शतपथब्राह्मणवाक्ये श्रुतः खलु। प्राणा वा ऋषयः ते प्रागेव आसन्, उत्पत्तेः प्रागेव आसन् इति तत्र वर्तते खलु। तस्य किम् उत्तरं सिद्धान्तिना वक्तव्यम् इति प्रश्नः। समाधानमुच्यते नैतत् मूलप्रकृतिविषयम्। अत्र सर्वजगदुत्पत्तेः प्राक्तन अवस्था न वर्ण्यते। प्राणाः प्राक् आसन् इति समस्त जगदुत्पत्तेः प्राक् सदैव सौम्येदमग्र आसीत् इति यदस्ति तादृशी अवस्था अत्र न वर्ण्यते। मूलप्रकृतिविषये इयं श्रुतिर्न, किन्तु अवान्तरप्रकृतिविषये तत् कथम् इति निरूप्यते। अप्राणो ह्यमनः शुभ्रः यक्षरात् परतः परः इति मूलप्रकृतेः तेषां नेट् किञ्चित् न्यूनमस्ति। श्रूयते वा? केकर्गा? इदानीमेव श्रूयते। अदावद् इत्युक्ते मूलप्रकृतेः अप्राणो ह्यमनः शुभ्रः, मूलप्रकृतिपदेन अत्र ब्रह्म स्वीकर्तव्यम्। ब्रह्म प्राणरहितं मनोरहितम् इत्येवं निर्दिष्टमस्ति। तर्हि उत्पत्तेः प्रागेव प्राणाः सन्ति चेत्, मनः अस्ति चेत् कथम् अप्राणः अमनाः इति मूलप्रकृतिविषये विशेषणं युज्यते? तस्मात् इदं वाक्यं मूलप्रकृतिविषयं न, नाम ब्रह्मविषयं न, किन्तु अवान्तरप्रकृतिविषयं त्वेतत् स्वविकारापेक्षं प्रागुत्पत्तेः प्राणानां सद्भाव अवधारणम् इति द्रष्टव्यम्। तत्र पञ्चभूतसृष्टि अनन्तरं सूक्ष्मसृष्टेः परं स्थूलसृष्टेः प्राक् या अवस्था ता अवस्था अत्र वर्ण्यते, न तु सर्वसृष्टेः प्राक्तनी अवस्था इयम्। एवञ्च स्थूलसृष्टिः न जाता, तदा प्रश्नः असद्वा इदम् अग्र आसीत्, तदाहुः किं तदसदासीत्? ऋषयः वावते अग्रे असदासीत्। के ते ऋषयः? प्राणा वाव ऋषयः। यथा प्राणाः सूक्ष्मसृष्टौ वर्तन्ते इति कृत्वा सूक्ष्मसृष्टिः स्थूलसृष्टेः प्रागेव सञ्जाता। अतः यदा स्थूलसृष्टिर्न जाता तस्यां दशायां விட்டு போறதா? நடுவுல கொஞ்சம் விட்டு போறது. ஆமா.
எனக்கு உங்க இதே தெரிய சமயத்துல விட்டு போறது. அதான் நெட்வொர்க் என்னதுனாலன்னு கொஞ்சம் தெரியல. கொஞ்சம் இதா இருக்கு. व्याकृत विषयाणाम् अपि भूयसीनाम् अवस्थानां श्रुतिस्मृत्योः प्रकृतिविकार भाव प्रसिद्धेः। स्वान्तर प्रकृतिः इत्युक्ते मूल प्रकृतिः अविकृतिः, परन्तु अवान्तर प्रकृतयः किञ्चित् प्रति कार्य विकृतयः भवन्ति, किञ्चित् प्रति प्रकृतयः भवन्ति। तादृशी अवस्था अपि अस्ति। परमकारणात् उत्पन्नम् अन्यस्य कार्यस्य तज्जनकम्। एकः पुत्रः स्वपुत्रं प्रति पिता भवति, स्वपितरं प्रति पुत्रो भवति इति यथा, तथा अवान्तरप्रकृतयः अपि लोके सन्ति। तद्विषये इयं श्रुतिरस्ति। इतः परं गौण्यसम्भवात् इति एकं वियदधिकरणेऽपि सूत्रमस्ति। केचन व्याख्यातारः गौण्यसम्भवात् इति तत्र यथा गौणी असम्भवात् इति व्याख्यानं कृतवन्तः, तथैव अस्मिन् अधिकरणेऽपि सूत्रव्याख्यानं कृतवन्तः, परन्तु तन्न युज्यते। भाष्यकारैः तत्र गौणी असम्भवात् इति पूर्वपक्षसूत्रं वियदधिकरणे तद्योजितम्। अत्र तु तत् सिद्धान्तसूत्रं गौण्याः असम्भवः इति एकपदतया योजितं। तदेव इदानीम् उच्यते केषाञ्चित् व्याख्यानं न समीचीनम् इति प्रदर्श्यते। वियदधिकरणे हि गौण्यसम्भवात् इति पूर्वपक्षसूत्रत्वात् गौणीजन्मश्रुतिः असम्भवात् इति व्याख्यातम्। प्रतिज्ञाहान्या च तत्र सिद्धान्तः अभिहितः। सिद्धान्तः गौणी न, तत्रापि श्रुतिः मुख्या एव, उत्पत्तिश्रुतिः। इह तु सिद्धान्तसूत्रत्वात् गौण्याः जन्मश्रुतेरसम्भवात् इति व्याख्यातम्। एवञ्च सिद्धान्ते तु गौणी न भवति जन्मश्रुतिः, तस्मिन् अधिकरणेऽपि तथा अस्मिन् अधिकरणेऽपि तथैव। तदनुरोधेन तु इदमेव व्याख्यान्तरं केषाञ्चित् व्याख्यानं नास्ति इति न समीचीनमिति उच्यते। तदनुरोधेन तु इहापि गौणीजन्मश्रुतिः असम्भवादिति व्याचक्षाणैः प्रतिज्ञाहानिः उपेक्षिता। इदं सिद्धान्तसूत्रं। सिद्धान्तसूत्रेऽपि पूर्वपक्षसूत्रवत् व्याख्यानं क्रियते चेत् प्रतिज्ञाहानिदोषस्य आपत्तिः वर्तते, प्रतिज्ञाहानिः उपेक्षिता स्यात्। तत्प्राक्श्रुतेश्च इतश्च अहं पठामि वा? पठन्तु। इतश्च आकाशादीनामिव प्राणानाम् अपि मुख्य इव जन्मश्रुतिः। यत् जायते इति एकं जन्मवाचिपदं प्राणेषु प्राक्श्रुतं सत् उत्तरेष्वपि आकाशादिषु अनुवर्तते। एतस्मात् जायते प्राणः इत्यत्र आकाशादिषु मुख्यं जन्मेति प्रतिष्ठापितम्। तत्सामान्यात् प्राणेष्वपि मुख्यमेव जन्म भवितुमर्हति। न हि एकस्मिन् प्रकरणे एकस्मिंश्च वाक्ये एकः शब्दः सकृत् उच्चरितः बहुभिः सम्बध्यमानः क्वचिन् मुख्यः क्वचित् गौणः इत्यध्यवसातुं शक्यम् वैरूप्यप्रसङ्गात्। तथा स प्राणमसृजत प्राणाच्छ्रद्धाम् इत्यत्रापि प्राणेषु श्रुतः सृजतिः परेष्वपि उत्पत्तिमत्सु श्रद्धादिषु अनुषज्यते। यत्रापि पश्चाच्छ्रुतः उत्पत्तिवचनशब्दः पूर्वैः सम्बध्यते तत्रापि एष एव न्यायः। यथा सर्वाणि भूतानि व्युच्चरन्ति इत्ययम् अन्ते पठितः व्युच्चरन्ति शब्दः पूर्वैरपि प्राणादिभिः सम्बध्यते। तत्प्राक्श्रुतेश्च अस्मिन् सूत्रे किमुच्यते इत्युक्ते एकस्मिन्नेव वाक्ये प्राणानां तद्भिन्नानां च उत्पत्तिः श्रूयते। तत्र यथा उदाहरणार्थं मुण्डकोपनिषदि एतस्मात् जायते प्राणः मनः सर्वेन्द्रियाणि च इति अस्ति। तत्र जायते इति एकमेव पदं प्राणो जायते, मनः जायते, इन्द्रियाणि जायन्ते सर्वत्र अनुषञ्जनीयं वर्तते। तत्र एकवारं श्रुतम् इदं पदं अन्यत्र मुख्यं खं वायुः इत्यादौ मुख्यं खं जायते वायुर्जायते इत्यादौ जायते इति जन्मपदं मुख्यं, जन्मवाचिपदं मुख्यं। केवलम् इन्द्रियविषये एव गौणम् इति कथं वक्तुं शक्यते?
एकवारमेव श्रुतं पदं तदेव पदम् अनुषज्यते इन्द्रियाणि जायन्ते इत्यत्रापि तर्हि अस्यां दशायां तत्र पदस्य यः एकत्र अर्थः उक्तः स एव अर्थः सर्वत्र स्वीकर्तव्यः। मुख्यार्थश्चेत् मुख्यार्थः, गौणार्थश्चेत् गौणार्थः। एवञ्च खं वायुः इत्यादौ तु मुख्यं जन्म इति नव्यदश्रुतेः इत्यादिना निरूपितमस्ति इति कृत्वा ततः तदेव पदम् इन्द्रियाणि जायन्ते वाइस इत्यत्रापि अनुषक्तम् इति कृत्वा इन्द्रियाणाम् अपि मुख्यं जन्मैव वदति इति अत्र निरूप्यते। इतश्च आकाशादीनामिव प्राणानामपि मुख्यैव जन्मश्रुतिः यत् इति यस्मादित्यर्थे जायते इति एकं जन्मवाचि पदं प्राणेषु प्राक् श्रुतं सत् उत्तरेष्वपि आकाशादिषु अनुवर्तते एतस्मात् जायते प्राणः इत्यत्र तत्र खं वायुर्ज्योतिः आपः पृथिवी विश्वस्य धारिणी सर्वत्र जायते जायते इति तदेव जायते इति एकं पदम् अनुषज्यते। आकाशादिषु मुख्यं जन्मेति प्रतिष्ठापितं नवविधश्रुतेः एतेन मातरिश्वा व्याख्यातः इत्यादि अधिकरणेषु तत्सामान्यात् तुल्यत्वादित्यर्थः प्राणेष्वपि मुख्यमेव जन्म भवितुम् अर्हति। न हि एकस्मिन् प्रकरणे एकं प्रकरणम् एकस्मिन् वाक्ये श्रुतः एकः शब्दः अनेकेषु वाक्येषु अनुषञ्जनीयः वर्तते तर्हि तत्र यस्मिन् श्रुते वाक्ये यः अर्थः स एव अर्थः अनुषक्तेऽपि पदे स्वीकर्तव्यः, न तु एकत्र मुख्यार्थः अपरत्र गौणार्थः इति नियमः प्रदर्श्यते। यदा एकत्र अनुषक्तं पदं मुख्यार्थम् अपरत्र गौणार्थम् इति उच्यते तदा वैरूप्यदोषः आयाति, वैरूप्यप्रसङ्गः। तस्मात् वैरूप्यपरिहाराय एक एव अर्थः अनुषक्तेष्वपि तस्य पदस्य स्वीकर्तव्यः। एवमेव सप्राणमसृजत प्राणाच्छ्रद्धाम् इत्यत्रापि एकम् असृजत इति पदं प्राणे श्रद्धा इन्द्रियं सर्वत्र अनुवर्तते। तत्रापि मुख्या उत्पत्तिरेव अस्ति इति वक्तव्यम्। कुत्रचित् उत्पत्तिवाचकं पदं वाक्ये अन्ते श्रुतं पूर्वत्र तत्रापि अयमेव न्यायः। तत्र दृष्टान्तः उच्यते यथा सर्वाणि भूतानि विचरन्ति एतस्माद् आत्मनः सर्वे लोकाः सर्वे देवाः सर्वाणि भूतानि विचरन्ति इति ततः निर्गच्छन्ति जायन्ते इत्यर्थे विचरन्ति पदम् अत्र प्रयुक्तम्। एवञ्च सर्वाणि भूतानि विचरन्ति इति अन्ते श्रुतः अयं विचरन्ति शब्दः पूर्वत्रापि सम्बध्यते। एतस्मादेव सर्वे लोकाः विचरन्ति, एतस्मादेव सर्वे देवाः विचरन्ति इति। एवञ्च व्युच्चरन्ति इति जायन्ते इत्यर्थे अयं शब्दः अत्र प्रयुक्तः अस्ति। तर्हि अत्रापि मुख्यं जन्म एव सर्वत्र स्वीकार्यम्। इतः परं तत्पूर्वकत्वाद्वाचः इति अग्रिमं सूत्रम्। तत्र भाष्यपठनं करोमि प्रथमतः। तत्पूर्वकत्वाद्वाचः यद्यपि तत्तेजोसृजत इत्येतस्मिन् प्रकरणे प्राणानाम् उत्पत्तिः न पठ्यते, तेजोबन्नानाम् एव त्रयाणां भूतानाम् उत्पत्तिश्रवणात्, तथापि ब्रह्मप्रकृतिकतेजोबन्नपूर्वकत्वाभिधानात् वाक्प्राणमनसां तत्सामान्याच्च सर्वेषामेव प्राणानां ब्रह्मप्रभवत्वं सिद्धं भवति। तथा हि अस्मिन्नेव प्रकरणे तेजोबन्नपूर्वकत्वं वाक्प्राणमनसाम् आम्नायते। अन्नमयं हि सौम्यमनः आपोमयः प्राणस्तेजोमयी वागिति। तत्र यदि तावत् मुख्यमेव येषाम् अन्नादिमयत्वं ततो वर्तते एव ब्रह्मप्रभवत्वम्। अथ भाक्तं तथापि ब्रह्मकर्तृकायां नामरूपव्याक्रियायां श्रवणात् येनाश्रुतं श्रुतं भवति इति च उपक्रमात् ऐतदात्म्यमिदं सर्वम् इति च उपसंहारात् श्रुत्यन्तरप्रसिद्धेश्च ब्रह्मकार्यत्वप्रपञ्चनार्थमेव मन आदीनाम् अन्नादिमयत्ववचनम् इति गम्यते। तस्मादपि प्राणानां ब्रह्मविकारत्वसिद्धिः।
तत्पूर्वकत्वाद्वाचः इति इदम् एकं सूत्रम्। अत्र छान्दोग्यस्य षष्ठाध्यायं पश्यामश्चेत् तत्र पञ्चसु भूतेषु तृतीयं भूतं यद्वर्तते तेजः, तदारभ्य सृष्टिप्रक्रिया कथिता। अस्तु, तत्र तत् तेजो सृजत, तद् अपः असृजत, तत् अन्नमसृजत, ता अन्नमसृजन्त इति अस्ति। अस्तु, त्रयाणां भूतानां सृष्टिकथनेऽपि द्वयोः अपशिष्टयोर्भूतयोरपि सृष्टिः तत्र सङ्ग्राह्या इति वियदधिकरणे न्यायः उक्तः। परन्तु तत्र इन्द्रियाणां सृष्टिः नोक्ता इति अस्माकं प्रतिभाति। यतः पृथक् वाक्यं न श्रूयते इन्द्रियाणाम् उत्पत्तौ। तथापि इन्द्रियाणाम् उत्पत्तिरस्ति इत्यत्र गमकं तत्र वर्तते इति अत्र प्रदर्श्यते। किं प्रदर्श्यते इत्युक्ते अन्नमयं हि सौम्यमनः आपोमयः प्राणः तेजोमयी वाक्। अत्र इन्द्रियद्वयं गृहीतम्। अन्नमयं मनः, मनः इति एकम् इन्द्रियम्। मनः इन्द्रियं मनः पृथक् गृहीतम् इति त्यज्यते चेदपि तेजोमयी वाक् इति वाक् तु इन्द्रियमेव। अत्र तेजोमयी इति मयट् विकारार्थे वर्तते। तथा च तेजः नाम किं भवति? तृतीयभूतं तेजः, अग्निः। एवञ्च तद्विकारः वाक्। वाक् एकम् इन्द्रियं, तच्च इन्द्रियं तेजोविकारः इति अस्यां श्रुतौ वर्तते। अर्थात् तेजसः उत्पन्नं इन्द्रियं वाक्। यदि इन्द्रियाणाम् उत्पत्तिरेव नास्ति, इन्द्रियाणि अनादीनि, तर्हि तेजोमयी वाक् इति कथं वक्तुं शक्यते? एवञ्च वाचः तेजः कार्यत्वं वदन्ति इयं श्रुतिः अन्येषाम् अपि इन्द्रियाणां तत्तद्भूतकार्यत्वम् अनुमन्यते, ज्ञापयति। एवञ्च यद्यपि साक्षात् इन्द्रियाणां सृष्टिः छान्दोग्यषष्ठे कण्ठतः नोच्यते, तथापि तेजोमयी वाक् इति ज्ञापकम् अन्येषामपि इन्द्रियाणां तत्तत् बोधयति इति अत्र उच्यते। तत्पूर्वकत्वाद् वाचः इति सूत्रे वाचः तेजोरूप तृतीयभूतकार्यत्वं यस्मात् तत्र उक्तं, तद्बलादेव सर्वेषाम् इन्द्रियाणां तत्तद्भूतकार्यत्वं यथा अन्यत्र वर्णितं स्वीकर्तव्यम्। भाष्ये यद्यपि तत्तेजो सृजत इत्येतस्मिन् प्रकरणे प्राणानाम् उत्पत्तिः न पठ्यते, तत्र पृथक् प्राणा उत्पन्नाः इति एकं वाक्यं नास्ति। तेजोबन्नानामेव त्रयाणां भूतानाम् उत्पत्तिश्रवणात्, तत्र त्रयाणां भूतानामेव उत्पत्तिः साक्षात् श्रुता अस्ति। तथापि ब्रह्म प्रकृतिक तेजोबन्नपूर्वकत्व अभिधानात् वाक् प्राणमनसाम्। ब्रह्म प्रकृतिकं त्रयमपि, तेजः, आपः, अन्नं नाम पृथिवी। तेजोबन्न इति तेजः, आपः एवं पृथिवी, एतद् भूतत्रयम् उच्यते। तत् प्रकृतिकत्वं वाक् प्राणमनसां श्रुतम्। कथं श्रुतम्? अन्नमयं हि सौम्यमनः आपोमयः प्राणः तेजोमयी वाक् इति। तेन किं ज्ञायते? वाक् प्राणमनसां तेजोबन्नपूर्वकत्वाभिधानात् तत्सामान्याच्च सर्वेषामेव प्राणानां ब्रह्मप्रभवत्वं सिद्ध्यति। एवञ्च ब्रह्मप्रभवाणि तेजोबन्नानि, तेजोबन्नप्रभवाणि वाक् प्राणमनांसि, तर्हि ब्रह्मप्रभवत्वमपि आगतं किल? तद्वत् सर्वेषामपि प्राणानां नाम इन्द्रियाणां ब्रह्मप्रभवत्वं ज्ञाप्यते अनेन। कथं वर्तते इति वाक्यम् इदानीं पठ्यते। अस्मिन्नेव प्रकरणे तेजोबन्नपूर्वकत्वं वाक् प्राणमनसाम् आम्नायते। अन्नमयं हि सौम्यमनः आपोमयः प्राणः तेजोमयी वाक् इति। तत्र यदि तावत् मुख्यमेव येषाम् अन्नादिमयत्वं, ततो वर्तते एव ब्रह्मप्रभवत्वम्। अत्र अन्नमयत्वं मुख्यं वा न वा इति द्वेधा व्याख्यानं वर्तते। तत्र किमस्ति? तत्र इदं निरूपितं
यदि मनसः अन्नमयत्वं ज्ञातव्यं तर्हि एकं कार्यं कुरु। श्वेतकेतुं प्रति तदीय पिता उपदिशति। 15 मासीः 15 दिनपर्यन्तम् अशनं मा कुरु, भोजनं मास्तु, कामम् अपः पिब, जलमात्रं पातव्यम्। यतः जलमपि न पास्यति चेत् तदानीं प्राणविच्छेदो भविष्यति। आपोमयः प्राणः न पिबतः विच्छेद्यते इति। एवमेव कृत्वा सः आगच्छति। 15 दिनानन्तरं केवलं जलमात्र अशनः आगच्छति। तदा गुरुः पृच्छति, उच्यतां तत्र ऋग्वेदं ब्रूहि यजुर्वेदं ब्रूहि इति वदति। सा वदति किमपि न भाति, न वै मा प्रतिभान्ति भोः, किमपि न भाति। इदानीं सः वदति गुरुः, इदानीम् अशान गत्वा भोजनं कुरु, अनन्तरम् आगच्छ। अयं भुक्त्वा आगतः। इतः परं यत्किमपि पृच्छति सर्वं वदति। एवम् अन्वयव्यतिरेकाभ्यां गुरुः शिष्यं बोधयति, पश्यतु यदा भोजनं नास्ति तदा मनः कार्यं न कृतवत्, किमपि स्मरणं न जातं। भोजने अन्नभोजने सति तु इदानीं सर्वं स्मर्यते मनसा। तेन किं ज्ञायते? मनसः अन्नेनैव बलं दीयते। एवञ्च अन्नभोजनाभावे मनः स्मरणादिकार्यं न करोति। अन्नभोजने सति अन्नस्य बलं प्राप्य स्वकार्यं करोति। तस्मात् मनः अन्नमयम् इति बोधितं तत्र 6ष्ठाध्याये। एवञ्च अन्नमयत्वम् एवं रीत्या यद् बोधितं तत् अन्नजनित बलाधारयुक्तं मनः इत्यर्थे वर्तते। साक्षात् आचार्य अन्नविकारः भवति वा न वा इति नमस्कार आचार्य, अत्र अन्नाभावे मनसः प्रवृत्त्यभावः एवं जल जलपानाभावे प्राणस्य निर्गमनम् इत्यादिकं तु दृश्यते, परन्तु वाचां नाम वाचः तेजस्त्वं कथम् अवगन्तव्यं? नाम तेजसा सम्बन्धः। तत् अस्माभिः ऊहनीयम् इति भाष्यकारैर्वर्णितम्। इदं द्वयमपि ज्ञायते, दृश्यते। यदा ईषदपि तेजः सम्बन्धो नास्ति, केवलं पार्थिवमेव कश्चित् भक्षयति चेत् तस्य वाक्प्रवृत्तिरेव न स्यादिति ज्ञायते। केषाञ्चित् प्राणिनां केवलं जले विद्यमानानाम्, इदानीं मत्स्यादीनां तथा स्वरः न श्रूयते खलु। स्वरः न श्रूयते, कण्ठस्वरः। वाक् तथा कार्यं न करोति, वागिन्द्रियम्। एवञ्च समीचीनतया कण्ठस्वरः कस्य भवति इत्युक्ते यः सम्यक् घृतादिकं सेवते। एवञ्च तेजोरूपं घृतादिकं खलु, तेजोघृतम् इति। एवञ्च घृतादिकं सम्यक् यः भक्षयति तस्य कण्ठस्वरः मधुरः समीचीनः श्राव्यः भवति खलु। तेन ज्ञातव्यं तेजोमयी वाक् इति। एवञ्च कण्ठस्वरस्य समीचीनता सुस्वरत्वसिद्ध्यर्थं केचन तैलपानादिकं कुर्वन्ति इति भाष्यकारैः उक्तम्। तथा क्रियते चेदेव कण्ठस्वरः समीचीनः भवति। मनवतेव अत्र तेजसः नाम तेजसा उत्पन्नस्य आज्यस्य ग्रहणेन वृद्धिर्दृश्यते। यत्र तेजसः न्यूनता जले तत्र तु किं न्यूनतापि दृश्यते वाचः इति गमकं कृत्वा अस्माभिः अवगन्तव्यम्। तथैव तथैव। केवलं जलपायिनः प्राणिनः सन्ति जले, तेषां कण्ठस्वरः न श्रूयते एवमेवम् इति। तत्र यदि तावत् मुख्यं येषाम् अन्नादिमयत्वं ततः वर्तते एव ब्रह्मप्रभवत्वं। ब्रह्मप्रभवत्वम् अस्ति, तत्र संशयो नास्ति। अथ भाक्तम् अन्नमयत्वम् अत्र अन्नोपकारजन्य बलवत्वं न तु साक्षात् जन्यत्वम् इति उच्यते चेदपि ब्रह्मकर्तृकायां नामरूपव्याक्रियायां श्रवणाय एतत् सर्वं कुत्र अस्ति? तदेव सौम्येदमग्रासीत् इत्यारभ्य उक्तं तस्मिन् प्रकरणे वर्तते। सर्वं ब्रह्मणसकाशादेव उत्पन्नम् इति।
किञ्च येनाश्रुतं श्रुतं भवति अमतं मतम् अविज्ञातं विज्ञातमिति इति एकविज्ञानेन सर्वप्रतिज्ञया उपक्रमः वर्तते। अन्ते च अयि तदात्म्यमिदं सर्वं तत्सत्यं स आत्मा तत्त्वमसि श्वेतकेतो एतदात्मकं सर्वं ब्रह्मात्मकं सर्वम् इति उपसंहारः वर्तते। तेन ब्रह्मकार्यत्वं तु वर्तते एव। तेजः कार्यत्वम् अस्ति वा न वा, परन्तु ब्रह्मकार्यत्वं तु अस्ति वा इत्यत्र संशयो नास्ति इति प्रदर्श्यते। ब्रह्मकार्यत्वप्रपञ्चन श्रुत्यन्तरप्रसिद्धेश्च ब्रह्मकार्यत्वप्रपञ्चनार्थमेव मन आदीनाम् अन्नादिमयत्ववचनम् इति गम्यते। अन्नादिमयत्वादिकं किमर्थम् उच्यते इत्युक्ते अन्नमयमेव इति चिन्ता अपेक्षा नास्ति। मनः पार्थिवम् इति कथने तथा तात्पर्यं नास्ति, परन्तु पृथिव्यादिकं यस्माद् उत्पन्नं ब्रह्मणः सकाशात् तस्य ब्रह्मणः कार्यमेव एतत् सर्वमपि। एवञ्च ब्रह्मप्रकृतिकत्वं तु वर्तते एव इति निरूपितम्। तस्मादपि प्राणानां ब्रह्मविकारत्वसिद्धिः एवञ्च ब्रह्मकार्यत्वं प्राणानाम् अवश्यं सिद्ध्यति। इदम् अधिकरणं समाप्तम्। तर्हि अत्र अहं विरामं। अग्रे प्राणानां संख्याविषये कति प्राणा कति इन्द्रियाणि इति संख्याविषयम् अधिकरणम् आयाति। तत् इदानीं मम गन्तव्यमस्ति। ते आगच्छामि इत्युक्तवन्तः, वयं प्रतीक्षिष्यामः। एवम्। नमस्कारः। यदि भवन्तः महेश्वरशास्त्रिणः इदं पश्यन्ति तेषां, तर्हि श्वः आगन्तुं शक्यते वा इति प्रष्टुं अवश्यम् अहं सूचयामि। श्वः साक्षात् आगच्छति वा, साक्षात् न आगन्तुं प्रभवति, यदा विरामः नास्ति, परन्तु एवं रीत्या जूम् द्वारा आगन्तुं प्रभवति। अहं तत्सकाशे सूचयामि। अवश्यं सूचयन्तु। यदि शक्यते ततः एव पितृव्यपादानाम् आह्वानं क्रियते चेत् अस्माभिः मर्यादारूपेण अस्माभिरपि उच्यते। आम्, एवं समीचीनं समीचीनं। नमस्कारः। इन्द्रियाण्यादीनि सृज्यन्ते वा परात्मना इष्टे प्रागृषीणाम् ऐषां सद्भावोक्तेरनादिता इति पूर्वपक्षः। इन्द्रियाणि अनादीनि सृज्यन्ते परमात्मना। न्यायमालाय अस्य अधिकरणस्य विषयः इन्द्रियादीनि अनादि वा परमात्मना सृष्टा वा इति प्रश्नः। सृष्टे प्राक् ऋषीणाम् ऐषां सद्भावोक्तेः अनादिता। इन्द्रियविषयमधिकृत्य पूर्वमेव वेदे उपनिषदि उक्तत्वात् अनादि एव इति पूर्वपक्षः। एकबुद्ध्या सर्वबुद्धेः भौतिकत्वात् जनिश्रुतेः उत्पद्यन्ते दसद्भावः प्रागवान्तरसृष्टितः। एकविज्ञानेन सर्वविज्ञानम् इति न्यायेन बुद्ध्या पूर्वं श्रुतेः उक्तत्वात् तत्सर्वम् अनादिरेव इति पूर्वपक्षेण उक्त्वा उत्पद्यन्ते प्रागवान्तर सृष्टितः अवान्तरसृष्टिना उत्पद्यते एव इति सिद्धान्तिकः अस्मिन् अधिकरणस्य विषयः इति वैयासिकज्ञानमहोदयः आगमिष्यन्ति। மணிக்கு அவர் முடிச்சுக்கட்டும், நான் வந்து சேர்ந்துக்கிறேன் அப்படின்னு சொன்னேன். चिकित्सा अस्ति तेषां वा स्वामी